अस्य श्री शनिश्चर स्तोत्रस्य दशरथ ऋषि शनिश्चर देवता त्रिष्टुप छंदः शनिश्चर प्रत्यर्थम जपे विनियोग दशरथ उवाच कोणंतको रुद्रयमोथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः स्थिरविनन्दनाय सुरासुरः किङ्कुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः स्थिरविनन्दनाय नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याः च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः स्थिरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः स्थिरविनन्दनाय शिलैर्यवेमाशगुणान्नदाने लोहीन नीलाम्बरदानतो वा कृणाति मन्त्रिर्निजवासरे च तस्मै नमः स्थिरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्याद् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयम्भुर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्तिधाय यदुः श्याममूर्ते तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सपुत्र हि पशुबान्धवैश्च पठेत्सु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रुद्रोऽन्तको यमः शौरिः शनिश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनिश्चरकृता पीडा न कदाचित् भविष्यति श्री शनिश्चर स्तोत्रं सम्पूर्णम्।